श्रीशनिकवचं चतुर्भुजं शनिदेवं चापतोणिं कृपाणकं वरदं भीमद्रष्टं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोधर्वमुकुटाभासं नीलगर्धरथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजङ्घ्रसंस्थितं सर्वपीडाहारं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं शनैश्चरः शिरो रक्षेत् मुखं भक्तार्तिनाशनः कर्णो कृष्णाम्बरः पातु नेत्रे सर्वभयङ्कर कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः भुजो मे सुभुजः पातु हस्तो नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरु मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फो गुणाकरः पातु पादो मे पङ्गुपादकः सर्वाणि च ममङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धायुक्तः सर्वान् कामान् वाप्नुयात्। चतुर्भुजं शनिदेवं चापतोणिं कृपाणकं वरदं भीमद्रष्टं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोधर्वमुकुटाभासं नीलगर्धरथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजङ्घ्रसंस्थितं सर्वपीडाहारं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं शनैश्चरः शिरो रक्षेत् मुखं भक्तार्तिनाशनः कर्णो कृष्णाम्बरः पातु नेत्रे सर्वभयङ्कर कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः भुजो मे सुभुजः पातु हस्तो नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरु मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फो गुणाकरः पातु पादो मे पङ्गुपादकः सर्वाणि च ममङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धायुक्तः सर्वान् कामान् वाप्नुयात्। चतुर्भुजं शनिदेवं चापतोणिं कृपाणकं वरदं भीमद्रष्टं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोधर्वमुकुटाभासं नीलगर्धरथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजङ्घ्रसंस्थितं सर्वपीडाहारं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं शनैश्चरः शिरो रक्षेत् मुखं भक्तार्तिनाशनः कर्णो कृष्णाम्बरः पातु नेत्रे सर्वभयङ्कर कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः भुजो मे सुभुजः पातु हस्तो नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरु मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फो गुणाकरः पातु पादो मे पङ्गुपादकः सर्वाणि च ममङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धायुक्तः सर्वान् कामान् वाप्नुयात्। चतुर्भुजं शनिदेवं चापतोणिं कृपाणकं वरदं भीमद्रष्टं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च। नीलरत्नैरलङ्कृतं। ज्वालोधर्वमुकुटाभासं नीलगर्धरथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं। कृष्णाम्बरधरं देवं द्विभुजं घ्रसंस्थितं सर्वपीडाहारं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं शनैश्चरः शिरो रक्षेत् मुखं भक्तार्तिनाशनः। कर्णो कृष्णाम्बरः पातु नेत्रे सर्वभयङ्कर। कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः। भुजो मे सुभुजः पातु हस्तो नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा। कटिं मे विकटः पातु उरु मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः। गुल्फो गुणाकरः पातु पादो मे पङ्गुपादकः। सर्वाणि च ममङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धायुक्तः सर्वान् कामान् वाप्नुयात्। चतुर्भुजं शनिदेवं चापतोणिं कृपाणकं वरदं भीमद्रष्टं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं। ज्वालोधर्वमुकुटाभासं नीलगर्धरथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं। कृष्णाम्बरधरं देवं द्विभुजं घ्रसंस्थितं सर्वपीडाहारं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं शनैश्चरः शिरो रक्षेत् मुखं भक्तार्तिनाशनः। कर्णो कृष्णाम्बरः पातु नेत्रे सर्वभयङ्कर। कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः। भुजो मे सुभुजः पातु हस्तो नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा। कटिं मे विकटः पातु उरु मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः। गुल्फो गुणाकरः पातु पादो मे पङ्गुपादकः। सर्वाणि च ममङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धायुक्तः सर्वान् कामान् वाप्नुयात्। चतुर्भुजं शनिदेवं चापतोणिं कृपाणकं वरदं भीमद्रष्टं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं। ज्वालोधर्वमुकुटाभासं नीलगर्धरथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं। कृष्णाम्बरधरं देवं द्विभुजं घ्रसंस्थितं सर्वपीडाहारं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं शनैश्चरः शिरो रक्षेत् मुखं भक्तार्तिनाशनः। कर्णो कृष्णाम्बरः पातु नेत्रे सर्वभयङ्कर। कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः। भुजो मे सुभुजः पातु हस्तो नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा। कटिं मे विकटः पातु उरु मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः। गुल्फो गुणाकरः पातु पादो मे पङ्गुपादकः। सर्वाणि च ममङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धायुक्तः सर्वान् कामान् वाप्नुयात्। चतुर्भुजं शनिदेवं चापतोणिं कृपाणकं वरदं भीमद्रष्टं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं। ज्वालोधर्वमुकुटाभासं नीलगर्धरथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं। कृष्णाम्बरधरं देवं। द्विभुजं गृहसंस्थितं सर्वपीडाहारं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं शनैश्चरः शिरो रक्षेत् मुखं भक्तार्तिनाशनः। कर्णो कृष्णाम्बरः पातु नेत्रे सर्वभयङ्कर। कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः। भुजो मे सुभुजः पातु हस्तो नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा। कटिं मे विकटः पातु उरु मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः। गुल्फो गुणाकरः पातु पादो मे पङ्गुपादकः। सर्वाणि च ममङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धायुक्तः सर्वान् कामान् वाप्नुयात्। चतुर्भुजं शनिदेवं चापतोणिं कृपाणकं वरदं भीमद्रष्टं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोधर्वमुकुटाभासं नीलगर्धरथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृहसंस्थितं सर्वपीडाहारं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं शनैश्चरः शिरो रक्षेत् मुखं भक्तार्तिनाशनः। कर्णो कृष्णाम्बरः पातु नेत्रे सर्वभयङ्कर। कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः। भुजो मे सुभुजः पातु हस्तो नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा। कटिं मे विकटः पातु उरु मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः। गुल्फो गुणाकरः पातु पादो मे पङ्गुपादकः। सर्वाणि च ममङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धायुक्तः सर्वान् कामान् वाप्नुयात्। चतुर्भुजं शनिदेवं चापतोणिं कृपाणकं वरदं भीमद्रष्टं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोधर्वमुकुटाभासं नीलगर्धरथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृहसंस्थितं सर्वपीडाहारं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं शनैश्चरः शिरो रक्षेत् मुखं भक्तार्तिनाशनः। कर्णो कृष्णाम्बरः पातु नेत्रे सर्वभयङ्कर। कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः। भुजो मे सुभुजः पातु हस्तो नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा। कटिं मे विकटः पातु उरु मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः। गुल्फो गुणाकरः पातु पादो मे पङ्गुपादकः। सर्वाणि च ममङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धायुक्तः सर्वान् कामान् वाप्नुयात्। चतुर्भुजं शनिदेवं चापतोणिं कृपाणकं वरदं भीमद्रष्टं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोधर्वमुकुटाभासं नीलगर्धरथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृहसंस्थितं सर्वपीडाहारं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं शनैश्चरः शिरो रक्षेत् मुखं भक्तार्तिनाशनः। कर्णो कृष्णाम्बरः पातु नेत्रे सर्वभयङ्कर। कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः। भुजो मे सुभुजः पातु हस्तो नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा। कटिं मे विकटः पातु उरु मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः। गुल्फो गुणाकरः पातु पादो मे पङ्गुपादकः। सर्वाणि च ममङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धायुक्तः सर्वान् कामान् वाप्नुयात्। चतुर्भुजं शनिदेवं चापतोणिं कृपाणकं वरदं भीमद्रष्टं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोधर्वमुकुटाभासं नीलगर्धरथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजङ्घ्रसंस्थितं सर्वपीडाहारं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं शनैश्चरः शिरो रक्षेत् मुखं भक्तार्तिनाशनः। कर्णो कृष्णाम्बरः पातु नेत्रे सर्वभयङ्कर। कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः। भुजो मे सुभुजः पातु हस्तो नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा। कटिं मे विकटः पातु उरु मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः। गुल्फो गुणाकरः पातु पादो मे पङ्गुपादकः। सर्वाणि च ममङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धायुक्तः सर्वान् कामान् वाप्नुयात्। इति श्री पद्मपुराणे शनैश्चर कवचं श्री शनैश्चरार्पणमस्तु। ॐ शं शनैश्चराय नमः।